गणेशपञ्चरत्नम् ॐ श्रीगणेशाय नमः मुदाकरात्तमोदकं सदा विमुक्तिसाधकम् कलाधरावतंसकं विलासिलोकरञ्जकम् अनायकैकनायकं विनाशिते भदैत्यकम् नाशुभाशुनाशक नमा तनायक नमा तनायकं न तेतराति नवोदिताक भास्व न मत्सुरि निर्जरम नताधिपदुर सुरेश्वरम निधी गजेशरम गणेश महेश्वरं तमाश्रये परात्परं निरन्तरं परात्परं निरन्तरम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरे भवत्रमक्षरम् कृपाकरं क्षमाकरं मुदाकरं यशस्करम् मनस्कर नमस्कृता नमस्क भास्व नमस्क भास्वर अकिंचनातिमाजनम सुरारी सुरारीगर्वचर्णम प्रपंचनाशभीषण धनंजयादिभूषण कपोलदानवारणं भजे पुराणवारणं भजे पुराणवारणम् नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिना तम एक दन्तमेव तं विचन्तयामि संततम् विचन्तयामि संततम् महा प्रगायति प्रभातके हृदि स्मरण गणेशवरं आरोग्य तामदुषिताम् सुसाहितिं सुपुत्रताम् समाहितायुरष्टभूतिमभ्युपैति सोचिरात् अभ्युपैति सोचिरात् इति श्रीमच्छङ्कराचार्यकृतं गणेशपञ्चरत्नस्तोत्रं सम्पूर्णम्